पशवः ऐन्द्रमहः नक्तङ्गारुह पद्यमादधाति पशूनेवावरुन्धे दिवाहवनीयम् इन्द्रियमेवावरुन्धे अर्धोदिते सूर्य आहवनीयमादधाति एतस्मिन् वै लोके प्रजापतिः प्रजा असृजत प्रजा एव तद्ययमानसृजते अथो भूतम् चैव भविष्यच्चावरुन्धे इडा वै मानवीयज्ञानो काशिन्यासीत् सा शृणोत् असुरा अग्निमादधत इति तदगच्छत् ताहवनीयमग्रादधत अथ गारुहपत्यम् अथान्वाहार्यपचनम् सा ब्रवीत् प्रतीच्येषा गुश्रीरगात् भद्रा भूत्वा परा भविष्यन्तीति यस्यैवमग्निराधीयते प्रतीच्यस्य श्रीरेति भद्रो भूत्वा परा भवति सा शृणोत् देवा अग्निमादधत इति तदगच्छत् तेन्वाहार्यपचनमग्रादधत अथ गार्हपत्यम् अथाहवनीयम् सा ब्रवीत् प्राच्येशागश्रीरगात् भद्रा भूत्वा सुवर्गम् लोकमेष्यन्ति प्रजान्तुलमेष्यन्त इति यस्यैवमग्निराधीयते प्राच्यस्य श्रीरेति भद्रो भूत्वा सुवर्गम् लोकमेति प्रजान्तु न विन्दते साब्रवीडामनुम् तथा वा अहम् तवाग्निमाधास्यामि यथा प्रजया पशुभिर्मिथुनैर्जनिष्यसे प्रत्यस्मिन् लोके स्थास्यसि अभिसुवर्गम् लोकम् जेष्यसीति गार्हपत्यमग्रादधात् गार्हपत्यम् वा अनुप्रजाः पशवः प्रजायन्ते गार्हपत्येनैवास्मै प्रजाम् पशून् प्राजनयत् अथान्वाहार्यपचनम् तिर्यङ्गिव वा अयम् लोकः अस्मिन्नेव तेन लोके प्रत्यतिष्ठत् अथाहवनीयम् तेनैव सुवर्गम् लोकमभ्यजयत् यस्यैवमग्निराधीयते प्रजया पशुभिर्मिथुनैर्जायते प्रत्यस्मिन् लोके तिष्ठति अभिसुवर्गम् लोकम् जयति यस्य वा अयथा देवतमग्निराधीयते आ देवताभ्यो वृष्यते पापीयान् भवति यस्य यथा देवतम् न देवताभ्यावृष्यते वसीयान् भवति भृगोणाम् त्वाङ्गिरसाम् व्रतपते व्रतेन दधामीति भृग्वङ्गिरसामादध्यात् आदित्यानाम् त्वा देवानाम् व्रतपते व्रतेन दधामीत्यन्यासाम् ब्राह्मणीनाम् प्रजानाम् वरुणस्य त्वाराज्ञो व्रतपते व्रतेन दधामि दिराज्ञः इन्द्रस्य त्वेन्द्रियेण व्रतपते व्रतेन दधामीति राजन्यस्य मनोस्त्वाग्रामण्यो व्रतपते व्रतेन दधामीति वैश्यस्य अर्भुणाम् देवानाम् व्रतपते व्रतेन दधामीति रथकारस्य यथा देवतमग्निराधीयते न देवताभ्यावृष्यते वसीयान् भवति ऋतौ त्वा सत्येन परिषिञ्चामीति सायम् परिषिञ्चति स
सत्यं वर्तेन परिषिञ्जामीति प्रातः अग्निर्वारतम् असावादित्यः सत्यम् अग्निमेव तदादित्येन सायं परिषिञ्जति अग्निनादित्यं प्रातः सह यावदहोरात्रे भवतः तावदस्य लोकस्य नार्तिर्नरिष्टिः नान्तो न पर्यन्तोऽस्ति यस्यैवं विदुषोऽग्निहोत्रं जुह्वति यौजेन देवं वेद यो वैताम् ब्रह्मणो वेद अमृतेनावृताम् पुरीम् तस्मै ब्रह्म च आयुः कीर्तिम् व्रजान् ददुः श्रियः कान्ताय कल्याणधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् Right.
प्रतिराज जनगा रवि चंद्र नयन
जीवांतरात्मा जीवमयुडया श्री वेंकट
अनुदिनमा।